तृणभक्षकः व्याघ्रः. The tiger that ate grass. कश्चन अनाथः व्याघ्रशावकः आसीत्. सः अजपरिवारे प्रवृद्धः. अन्य अजाः इव एषः अपि तृणं खादति स्म. ते यथा शब्दं कुर्वन्ति तथा एषः अपि शब्दं करोति स्म. क्रमेण सः ज्येष्ठव्याघ्रः जातः. There once lived an orphan tiger cub. It grew up in a family of goats. The goats ate grass and the cub did the same. They bleated and the cub bleated too. Gradually, the cub grew up to be a tiger. एकदा अन्यः कश्चन व्याघ्रः अजसमूहस्य उपरि आक्रमणं कृतवान्. तेषां मध्ये अन्यैः सह धावन्तं तृणभक्षकं व्याघ्रं दृष्ट्वा सः विस्मितः. तं भीतं व्याघ्रबालम् आकृष्य जलाशयसमीपं नीत्वा उक्तवान्, जले स्वमुखं पश्यतु, मम मुखमेव दृश्यते, एतत् मांसं खादतु इति. व्याघ्रबालः तथैव कृत्वा क्रमेण गर्जनं कर्तुम् आरब्धवान्. ततः निर्भीतया स्वगुरुणा सह वनं गतवान्. One day, a wild tiger attacked the flock. It was amazed to see the grass-eating tiger running away. The wild tiger dragged the timid cub to the water and said, "Look at your face in the water. It is just like mine. Eat this meat." Gradually, the little cub began to roar and soon moved to the forest fearlessly along with its master. उत्तमगुरुः अस्माकं निजस्वरूपं दर्शयति, सामर्थ्यम् अपि ज्ञापयति. A true teacher will guide you to discover yourself and realize your real potential.